अनन्तरूपोऽनन्तश्रेजितमन्युर्भयापहः चतुरास्रोगवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः पूर्वगा सत्पथाचार प्रणद प्रणव प्रणः प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेहात्मा जन्म मृत्यु जरातिगा भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यजुवा यज्ञङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृति यज्ञगुह्यम् अन्नमन्नादेव च आत्मयोनिस्वयं जातो वैखानः समगायनः देवकी नन्दना स्रष्टा सिति स पापनाशनः शङ्खवृन्नन्दकी चक्री सार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्री सर्वप्रहरणायुधो नमः इति वनमाली गदी स्वर्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् यैदं शृणुयान् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुद्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजाम् भक्तिमान्य सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् स प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रिय प्राप्नोति श्रेयः प्राप्नोत्यनुत्तमम् अभयं क्वचिदाप्नोति वीर्यं तेजस्स विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुचेत भीतस्तु मुच्येतावन्नापदः दुर्गाण्यातितरत्याशु पुरुषा पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपदायते इमं समधीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मा सुख शान्ति श्रीधीर्ति स्मृति कीर्तिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे देवोषचन्द्रार्कनक्षत्रं खं देशो भुर्महो दधि वासुदेवस्य वीर्येण विधितानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् जगद्वसे वर्तते लं कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकानि याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पितः आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः विषया पितरो देवा महाभूतानि धातवः जङ्गमाजन्मं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विश्वर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकान् व्यभूतात्मा भुङ्क्ते विश्वभुवव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितम् पठ्यते चेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमदं देवं जगता प्रभुमव्ययम्
व्ययम् वदन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरात्राणां त्राता भव जनार्दनः श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुम् इच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय सूत एव न संशयो न वैति व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु तं न वैति पार्वत्युवाच येनोपायेन लघुना विष्णुर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो श्री ईश्वर उवाच